श्रीगुरुभ्यो नमः। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। दशकम् 81 नरकासुरमुक्तियुं सुभद्राहरणम्। स्निग्धां मुग्धां सततमपि तां लालयन् सत्यभामा यातो भूयः सह खलु तया याज्ञसेनी विवाहम्। पार्थप्रीत्यै पुनरपि मनाग आस्थितो हस्तिपुर्यां शक्रप्रस्थं पुरमपि विभो संविधायागतो भूः। भद्रां भद्रां भवदवरजां कौरवेनार्त्यमानां त्वत्वाचातामहृत कुहनामस्करी शक्रसूनुः। तत्र कृतं बलमनुनयन् प्रत्यगास्तेन सार्धम् शक्रप्रस्थं प्रियसखमुदे सत्यभामा सहायः। तत्र क्रीडन्नपि च यमुनाकुलदृष्टां गृहीत्वा तां कालिन्दीं नगरमगमः खाण्डवप्रीणिताग्नी। भ्रातृत्रस्तां प्रणयविवशां देवपैतृष्वसेयीं राज्ञां मध्ये सपति जहृषे मित्रविन्दामवन्ती। सत्यां गत्वा पुनरुदवहो नग्नचित्नन्दनां तां बद्ध्वा सप्तापि च वृषवरान् सप्तमूर्तिर्निमेषात्। भद्रां नाम प्रदतुरथते देवसन्तर्दनाद्या तत्सोदर्यां वरद भवतः पाहि। तत्सोदर्यां वरद भवतः सापि पैतृष्वसेयी। पार्थतैर्यप्यकृतलवनं तोयमात्राभिलक्ष्यम् लक्ष्यं चित्वा सफलमवृता लक्ष्मणां मद्रकन्या। अष्टावेवं तव समभवन् वल्लभास्तत्र मध्ये शुश्रोतत्वं सुरपतिगिरा भौमदुश्चेष्टितानि। स्मृतायातं पक्षिप्रवरमधिरूढ स्वमगमो वहनङ्के भामामुपवनमिव आराति भवनम्। विभिन्दन् दुर्गाणि त्रुटितपृतानशोणितरसैः पुरं तावत् प्राग्ज्योतिषम् अकुरुता शोणितपुरम्। मुरस्त्वां पञ्चास्यो जलधिवनमध्यादुतपतत् सचक्रे चक्रेण प्रदलितशिरा मंशुभवता
स्तीर्णनरगम् स्तुतो भूम्या राज्यं सपदि भगदत्तेस्य तनये गजं चैगं दत्त्वा प्रचितयितः नागा निजपुरी खलेनाबद्धानां स्वगतमनसां षोडश पुनः सहस्राणि स्त्रीणाम् अपि च धनराशिं च विपुलम् भौमापाहृतकुण्डलं तदतितेर्दातुं प्रयातो दिवम् शक्रद्यैर्महितः समन्दयितया द्युस्त्रीषु दत्तह्रिया हृत्वा कल्पतरुं वृषाभिपतितं जित्वेन्द्रमभ्यागमः तत्तु श्रीमददोष ईदृश इति व्याख्यातुमेवाकृताः कल्पद्रुं सत्यभामा भवनभुविसृजन् कल्पद्रुं सत्यभामा भवनभुविसृजन् द्व्यष्टसाहस्रयोषा स्वीकृत्य प्रत्यगारं विहितबहुवपुर्लालयन् केळिभे